येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ अष्टाध्यायी सूत्रपाठे द्वितीयाध्याये प्रथमः पादः। विहन् अनुवदतु। इदानीं वयं द्वितीयाध्यायस्य पाठं कुर्मः। प्रथमपादस्य एकवारं पुनः पाठं कुर्मः। अद्य पूर्णपाठं कुर्मः। चत्वारः पाठाः समाप्ताः। तदनन्तरम् अभ्यासं कुर्मः। समर्थः पदविधिः। समर्थः पदविधिः समर्थः पदविधिः। श्रूयते वा? आं स श्रूयते। सुभामन्त्रिते पराङ्गवत्स्वरे सुभामन्त्रिते पराङ्गवत्स्वरे सुभामन्त्रिते पराङ्गवत्स्वरे प्राक्कडारात् समासः प्राक्कडारात् समासः प्राक्कडारात् समासः सह सुपा सह सुपा सह सुपा अव्ययीभावः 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 अव्ययं विभक्ति समीप समृद्धिवृद्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्तवचनेषु अव्ययौ विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्तवचनेषु अव्ययौ विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्व्य यौगपद्य सादृश्य संपत्ति साकल्यान्तवचनेषु यथा सादृश्ये यथा सादृश्ये यावदवधारणे सुप्रतिनामात्रार्थे सुप्रतिनामात्रार्थे शलाका संख्याः परिणा अक्षशलाका संख्याः परिणा भाषा विभाषा अपपरिबहिरञ्चवः पञ्चम्या अपपरिबहिरञ्चवः पंचम्या आङ्मर्यादाभिविध्योः आङ्मर्यादाभिविध्योः लक्षणेनाभिप्रति आभिमुख्ये अनुर्यत्समया यस्य चायामः तिष्ठद्गुप्रभृतीनि च तिष्ठद्गुप्रभृतीनि च पारे मध्ये षष्ट्या वा पारे मध्ये षष्ठ्या वा संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायाम् तत्पुरुषः द्विगुश्च द्वितीयाश्रितातीतपतितगतात्यस्तप्राप्तापन्नैः स्वयं तेन खट्वाक्षेपे
खट्वाक्षेपे खट्वाक्षेपे सामि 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 कालाः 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 अत्यन्तसंयोगे च अत्यन्तसंयोगे च तृतीया तत्कृतार्थेन गुणवचनेन तृतीया तत्कृतार्थेन गुणवचनेन पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्ष्णैः पूर्वसदृशसमोनार्थकलहनिपुणमिश्रश्लक्ष्णैः कर्तृकरणे कृता बहुलम् कर्तृकरणे कृता बहुलम् कृत्यैरधिकार्थवचने कृत्यैरधिकार्थवचने अन्नेन व्यञ्जनम् अन्नेन व्यञ्जनम् भक्ष्येण मिश्रीकरणम् भक्ष्येण मिश्रीकरणम् चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः पञ्चमी भयेन पञ्चमी भगेन अपेतापोढमुक्तपतितापत्रस्तैरल्पशः अपेतापोढमुक्तपतितापत्रस्तैरल्पशः स्तोकान्तिकदूरार्थकृच्छ्राणितेन स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन सप्तमी शौण्डैः सप्तमी शौण्डैः सिद्धशुष्कपक्वबन्धैश्च सिद्धशुष्कपक्वबन्धैश्च स्वांक्षेण क्षेपे त्वांक्षेण क्षेपे कृत्यैर्ऋणे कृत्यैर्ऋणे संज्ञायाम् तेनाहोरात्रावयवाः तेनाहोरात्रावयवाः तत्र तत्र क्षेपे क्षेपे पात्रे समितादयश्च पात्रे समितादयश्च पूर्वकालैकसर्वजरत् पुराणनवकेवलाः समानाधिकरणेन पूर्वकालैकसर्वजरत्पुराणनवकेवलाः समानाधिकरणेन दिक्सङ्ख्ये संज्ञायाम् दिक्सङ्ख्ये संज्ञायाम् तद्धितार्थोत्तरपदसमाहारे च तद्धितार्थोत्तरपदसमाहारे च संख्यापूर्वो द्विगुः संख्यापूर्वो द्विगुः कुत्सितानि कुत्सनैः कुत्सितानि कुत्सनैः पापाणके कुत्सितैः पापाणके कुत्सितैः उपमानानि सामान्यवचनैः उपमानानि सामान्यवचनैः उपमितं व्याघ्रादिभिः सामान्याप्रयोगे उपमितौ व्याघ्रादिभिः सामान्यप्रयोगे विशेषणं विशेष्येण बहुलम्
विशेषणं विशेष्येण बहुलं विशेषणं विशेष्येण बहुलं पूर्वापर प्रथम चरम जघन्य समान मध्यम मध्यम वीराश्च पुनः वदामि पूर्वापर प्रथम चरम जघन्य समान मध्यम वीराश्च पूर्वापरप्रथमचरमजघन्य समान मध्यम वीराश्च पूर्वापरप्रथमचरमजघन्य समान मध्यम वीराश्च श्रेण्यादयः कृतादिभिः श्रेण्यादयः कृतादिभिः तेन नैविशिष्टेनानै तेन नैविशिष्टेनानै सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः सन्महत्परमोत्तमोत्कृष्टाः दारकनागकुञ्जरैः पूज्यमानम् वृन्दारकनागकुञ्जरैः पूज्यमानम् कतरकतमौ जातिपरिप्रश्ने कतरकतमौ जातिपरिप्रश्ने किङ्क्षेपे ओटा युवतिस्तोककतिपय दृष्टिधेनुवशावेहत् बष्कयणी श्रोत्रियाध्यापकधूर्तैर्जातिः पोटा युवतिस्तोककतिपयदृष्टिधेनुवशा वेहद्बष्कयणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः पोटा युवतिस्तोककतिपयदृष्टिधेनुवशा वेहद्बष्कयणी प्रवक्तृश्रोत्रियाध्यापकधूर्तैर्जातिः प्रशंसावचनैश्च वा खलति पलितवलिनजरतीभिः युवा खलति पलितवलिनजरतीभिः कृत्यतुल्याख्या अजात्या वर्णो वर्णेन कुमारश्रमणादिभिः चतुष्पादो गर्भिण्या मयूरव्यंसकादयश्च समर्थोऽन्यपदार्थे च सिद्धशुष्कसन्महद्वादश समर्थोऽन्यपदार्थे च सिद्धशुष्कसन्महद्वादश इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः इति पाणिनीयसूत्रपाठे द्वितीयाध्याये प्रथमः पादः उत्तमम् इदानीं पुनरावर्तनं कुर्मः so people can raise their hands and tell the adhyayas or the padas which they have not practiced. People who have already practiced, please don't raise. Already if you have done one or two, please don't raise, because we have to give chance to everyone. I will just see what. G. Kishore. हरि ओम महोदय। प्रथमाध्याये प्रथमपादः। प्रथमपादं वा? वदतु। अथ पाणिनी सूत्रपाठे प्रथमाध्याये प्रथमपादः। वृद्धिरादैच् अदेङ् गुणः इको गुणवृद्धि न धातुलोप आर्थ धातुके नीति च दीदी वे वीताम्
हलोनन्तरा संयोगः मुखनासिका वचनोनुनासिकः तुल्यास्या प्रयत्नं सवर्णं न झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपाता एका जनां होत् सम्बुद्धौ शाकल्यस्येतावनाशे उयः उ ईदूतौ च सप्तं यर्थे दाधाग्वदाप् आद्यन्तवदे कस्मिन् तरप्तमपौगः बहुगणवतुडति संख्या श्नान्ता षट् दति च दीदिवे वीटाम् Dati cha after that. तक्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषा जसि प्रथमचरमतयाल् पार्थकतिपयनेमाश्च पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायां स्वमज्ञातिदनक्यायाम् अन्तरं बहिर्योगोपसंयानयोः स्वरादिनिपातमव्ययम् तद्दितश्चा सर्वविभक्तिः कृन्मेजन्तः त्वातो सुन्कसुनः अव्ययीभावश्च श्री सर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इग्गणसम्प्रसारणम् आद्यन्तौ टकितौ मिदचोन्त्यात् परः Ye cha ighras. हा अग्रज Ye cha ighlasva deshe. एक इग्रस्वादेशे षष्टि स्थाने योगा स्थानेन्तरतमः पुरण्ड्रपरः अलोन्त्यस्य निच् आधे परस्य अनेकाल्शि सर्वस्य स्थानिवादे अनेकाल्शित् सर्वस्य स्थानिवदादेशो नल विधौ. स्थानिवदादेशो नल् विधौ उच् परस्मिन् पूर्वविधौ Achaf parasmin. अच् परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरेयालोप स्वर सवर्णानुस्वरादीर्घ स्वर्विधिषु द्विर्वचने च आदर्शनल्लोपः प्रत्ययस्य श्लुक्लुपः प्रत्ययलोपे प्रत्ययलक्षणं न लुमताङ्गस्य अचोन्त्यादिति अलोन्त्यात् पूर्व उपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य स्वं रूपं शब्दस्य शब्दसंज्ञा अणुदित् सवर्णस्य चाप्रत्ययः तपरस्कालस्य आदिरन्त्येन सहेता येन विधिस्तदन्तस्य वृद्धिर्यस्याचामादिस्तद् वृद्धं त्यदादीनि च एङ् प्राञ्चो देशे एक प्राचां देशे वृद्धिर् आद्यन्तवद् अव्ययी भावः प्रत्ययस्लुक् 15 इति पाणिनि सूत्रपाठे प्रथमाध्याये प्रथमपादः। धन्यवादः। अन्यः कः वदति? To one or two places, Bhagini, you have to just sharpen the pronunciation. धन्यवादः। So you told without seeing or with the seeing of the book? पुस्तकं दृष्ट्वा उक्तवती वा? Last
15 I saw and told Mahoday. ओके अस्तु अभ्यासं करोतु अग्रे को का वक्तुमर्हति इच्छति का वा वक्तुम् इच्छति कृपया हस्तं प्रसारयन्तु प्लीज लिफ्ट योर हैंड इला अस्ति महोदय नमस्ते महोदय माता वा पुत्री वा माता माता तर्हि कः अध्यायः पूर्ण द्वितीयाध्याये प्रथमपादे 20 सूत्राणि वक्तुं कण्ठस्थी कृतवती वक्तुम् इच्छामि प्रथम अध्यायं सम्पूर्णम् उक्तवती वा आं महोदय गतसप्ताहे उक्तवती अस्तु द्वितीयाध्याये 20 सूत्राणि अस्तु वदतु अथ द्वितीयाध्याये प्रथमः पादः समर्थः पदविधिः शुभामन्त्रिते पराङ्गवत् स्वरे प्राक्कडारात् समासः सह सुपा अव्ययी भावः अव्ययं विभक्ति समीप समृद्धि विरुद्ध्यर्था भावात्यया सम्प्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्वे यौगपद्य सादृश्ये संपत्ति साकल्यान्तवचनेषु यथा सादृश्ये यावदवधारणे प्रतिनामात्रार्थे अक्षरशलाका संख्याः परिणा विभाषा अपपरिबहिरञ्च वः पञ्चम्या आङ्मर्यादाभिविध्योः लक्षणेनाभिप्रति आभिमुखे अनुर्यत्समया यस्य छायामः तिष्ठद्गुप्रभृतीनि च पारे मध्ये षष्ठ्या वा संख्यावंश्येन नदीभिश्च अन्यपदार्थे च संज्ञायाम् अस्तु धन्यवादः महोदय साई स्मृति किमपि कृतवती वा प्रथमाध्याये प्रथमः पादः कण्ठस्थीकृतवती एवम् अस्तु वदतु वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्थधातुके इति च वीधिवे वीटां हलोऽनन्तरा संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाच्छलौ ईदूते द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनां सम्बुद्धौ शाकल्यस्येतावनार्षे उयः उ ईदूतौ च सप्तम्यर्थे दाधाघ्वदाप आद्यन्तवदेकस्मिन् तरप्तमपौघः बहुगणवतुडति संख्या श्नान्ता षट् डति च तक्तवतो निष्ठा सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषाजसि प्रथमचरमतयाल्पार्थकतिपयनेमाश्च पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायां स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंव्यानयोः स्वरादिनिपातमव्ययम् तद्धितश्च सर्वविभक्तिः कृन्मेजन्तः वातोऽसुन्कसुनः अव्ययीभावश्च शिसर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इग्यणः सम्प्रसारणम् एङ् प्राचान् इग्यणः सम्प्रसारणम् एङ् प्राचान् देशे षष्ठीस्थाने योगात् इग्यणः सम्प्रसारणम् अनन्तरम् आद्यन्तौ टकितौ आद्यन्तौ टकितौ मिदचोन्त्यात् परः ए च इघ्रस्वदेशे षष्ठीस्थाने योगा स्थानेन्तरतमः उरण्ड्रपरः निच्च आदेः परस्य अलोन्त्यस्य निच्च
अलोन्त्यस्य निच्च आदेः परस्य अनेकाल्चित् सर्वस्य स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु निर्वचनेचि अदर्शनल्लोपः प्रत्ययस्य लुक्ष्लुलुपः प्रत्ययलोपे प्रत्ययलक्षणम् प्रत्ययलोपे प्रत्ययलक्षणम् अनुमताङ्गस्य अचोन्त्यादिति अलोन्त्यात् पूर्व उपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य स्वं रूपं शब्दस्याशब्दसंज्ञा अणुदित्सवर्णस्य च प्रत्ययः तपरस्तत्कालस्य आदिरन्त्येन सहेता येन विधिस्तदन्यस्य वृद्धिर्यस्याचामादिस्तद्वृद्धं यदादीनि च येन प्राचान् देशे अंतिम पंक्तिः साई स्मृति अंतिम वृद्धिराद्यन्तवदव्ययी भाव प्रत्ययस्य लुप्पञ्चद। अस्तु तत्र पूर्वं भवती किम् उक्तवती एतद् विषये इदानीम् अहं पृच्छामि पुनः। एकनिमिषम्। येन आदिरन्त्येन सहेता वदतु। आदिरन्त्येन सहेता अग्रे आदिरन्त्येन सहेता इज्ञणस् येन विधि आदिरन्त्येन सहेता येन विधिस्तदन्यस्य येन विधिस्तदन्तस्य येन विधिस्तदन्तस्य तदन्यस्य इति नास्ति। अस्तु अस्तु धन्यवादाः। अन्ये केऽपि वक्तुम् इच्छन्ति वा? द्वितीयपादं कोऽपि वक्तुम् इच्छति वा? प्रथमाध्यायस्य द्वितीयपादं ये न उक्तवन्तः ते एव हस्तं प्रसारयन्तु। पूर्वं ये महोदय उक्तवन्तः ते कृपया मा हस्तं प्रसारयन्तु। महोदय पूर्वम् उक्तवती चेत् कृपया मा प्रसारयतु। श्वेता प्रथमपादम् इच्छति महोदय। प्रथमपादं वा? मास्तु, द्वितीयपादमपि अद्य वदति चेत् पश्यामः। अनन्तरम् आगच्छामि प्रथमपादस्य कृते। अस्तु द्वितीयपादं महोदय। There are many people in the group who have put, I have done 2 padas, 3 padas. None of them are raising hands. What happened? यदा समयं दीयते तदा वक्तव्यं खलु. Otherwise, I will call the persons they have to do. If you raise hands yourself, you will be able to do it. R. Narayana Swami. नमस्ते, श्रूयते वा? श्रूयते। कति पादाः भवद्भिः उक्ताः? प्रथमाध्याये प्रथमपादः। तत्तु उक्तम्। इदानीं द्वितीयपादं वक्तुं शक्यते वा? न शक्नोमि। कदा अभ्यासः क्रियते? बहुदिनानि अभूवन्। अग्रिमकक्षायां द्वितीयपादः वक्तुं शक्नोमि। अस्तु, अवश्यम्। अग्रिमकक्षायां उमाशंकर। अहं कण्ठस्थी न कृतवती, क्षम्यताम्। दृष्ट्वा वक्तुं शक्यते वा? दृष्ट्वा पारायणं कर्तुं शक्नोमि। द्वितीयपादं पूर्वं कृतं वा? पूर्वं न कृतमिति मन्ये। 20 शायद कृतम् इति मन्ये। भवत्या पूर्वं कृतं वा क्लास् मध्ये?
अहं प्रयत्नं करोमि महोदय विशालं कृष्णन् एकनिमिषम् आ, हेमा भगिनी भवती पूर्वम् उक्तवती वा कक्षायाम्? एकवारम् उक्तवती परन्तु द्वितीय अध्यायम् उक्तवती वा इति न स्मरामि महोदय, यतः कण्ठस्थी न कर्तुं अशक्ता अभवत्। दृष्ट्वा पठतु। दृष्ट्वा पठामि। द्वितीयपादं दृष्ट्वा पठतु। विशालं भगिनी भवती तृतीयपादं दृष्ट्वा दृष्ट्वा वा वदतु। अस्तु महोदय। हेमा भगिनी द्वितीयपादं वदतु। अत्र भवान् स्क्रीन् शेर् करोति वा? करोमि। पुस्तकं नास्ति वा भवत्याः समीपे? अहम् अमेरिका मध्ये आसम्, तत्र सर्वं इदानीं मुम्बै मध्ये आगतवती, पुस्तकं तत्र अस्तु अस्ति। वदतु वदतु भगिनी, दृष्ट्वा पठतु। न अहं मया न अत्र न दृश्यते महोदय। ओह, न दृश्यते वा? न दृश्यते। इदानीं? इदानीं दृश्यते, इदानीं दृश्यते। अथ पाणिनीयसूत्रपाठे प्रथमाध्याये द्वितीयः पादः गाङ्गुटादिभ्यो ङित् विजयिष गाङ्कुटादिभ्यो ङित् गाङ्गुटादिभ्यो ङित् ङित् विजयिट विभाषोर्णोः सार्वधातुकमपित् असंयोगाद् असंयोगाल्लिट्कित् असंयोगाल्लिट्कित् इन्धि भवतिभ्यां च मृड घुध कुशक्लिशवदवसहक्त्वा रुदविदमुषग्रहि स्वपिप्रच्छसैश्च इको झल संश्च इको झल हलन्ताच्च लिङिसचाबात्मने पदेषु उश्च वागमः हनसि च यमो गन्धने विभाषोपयमने स्ताद्घोरिच्छ नक्त्वा सेट् निष्ठाशीङिस्वदिमिति क्ष्विदिदृशः मृषस्थितिक्षायाम् उदुपदा भावादिकर्मणोरन्यतरस्याम्। धन्यवादः भगिनी, धन्यवादः। धन्यवादः महोदय, क्षम्यताम्। विशालं कृष्णन्, can you tell from 21? 21 of second pada Mahodaya. Second pada. Are you seeing the book and telling, or you are without seeing? A little bit I can say without this also, but I am not confident, Guruji. Okay, you can read from 21. Okay. Udupadat, that one, no, Guruji? Yes. Okay. Udupadat bhavadi karmanonyatarasyaam pungatva no padatta pantatva panchilunchirtascha drishimrishikrishe kashyapasya ralodyupadatalotssamscha ukalo एकनिमिषं रलो व्युपधात् दलो व्युपदात् ओके हलादेः संश्च पुनः वदतु हलादेः संश्च ओके हलादेः संश्च इदानीम् अहं पुनः वदामि रलो व्युपधात् धलादेः संश्च ओके रलो व्युपदात् दलादेः संश्च वेरी गुड
संच ऊकालो जस्व दीर्घस्प्लुतः उच् अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः तस्यादित उदात्तमर्थः ह्रस्वम् एकश्रुतिदूरात् सम्बुद्धौ यज्ञकर्मण्यजपन्यूङ्ग सामसु उच्चैस्तरां भावषट्कारः विभाषाच्छन्दसि न सुब्रह्मण्यायां स्वरितस्य तूदात्तः देवब्रह्मणोरनुदात्तः स्वरितात् संहितायाम् अनुदात्तानाम् उदात्तस्वरितपरस्य सन्नतरः अपृक्तये काल् प्रत्ययः तत्पुरुष धन्यवादः धन्यवादः भगिनी धन्यवादः गुरुजी सुजाता भगिनी सुजाता अस्ति वा Okay, Sujata is not responding. Do we have Sonia? Sonia Bhagini? Hari Om. Ram Ram Ram. Ram Ram Bhagini. So, Apriktaye Kal Pratyaya. Puram Bhavati Uktavati va? I have to read, but I can read. Aprikta ekal pratyayah tatpurushah samanadhikaranam karmadharayah prathama nirdishtam samasa upasarjanam ekavibhakti cha purva nipate arthavadhatu धातुर प्रत्ययः प्रातिपदिकं कृत्तथित समासश्च कृत्तथित समासाश्च ह्रस्वो निपुंसके प्रातिपदिकस्य ह्रस्वो नपुंसके प्रातिपदिकस्य गोस्त्रियोरुपसर्जनस्य लुक्तथित लुकि इद्घोन्याः लुपि युक्तवत् व्यक्तिवचने विशेषणानाञ्च जातेः तदशिष्यसंज्ञा प्रमाणत्वात् तदशिष्यं संज्ञा प्रमाणत्वात् Very good, very good. लुब्योगा प्रख्यानात् योगप्रमाणे च तदभावे दर्शना स्यात् प्रथन प्रत्ययर्थावचनमर्थास्यान्या प्रमाणत्वात् कालोपसर्जने च तुल्याम् न्यात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् अस्मदोद्वयश्च फल्गुनी पृष्ठपदानां च फल्गुनी प्रोष्ठपदानां च नक्षत्रे छन्दसि पुनर्वस्वोरेकवचनं विशाखाय Sorry. Dhanyavadah Bhagini. Okay. Thank you. Well, you are tried well. It is. I think you are pronouncing correctly, but make sure you get to know the letters correctly. The Dirghandal you are missing. Kalopasar, Kalopa, Samas, Ashcha. All those, please take care. Astu. So next, Swarnalatha. Swarnalatha अस्ति वा? Okay, she is not responding. Bhavini Khimani. Bhavini Bhagini. अहं वर्गात्
भ्रमणं न न आगच्छामि अहं अस्तु भ्रमणं I'm sorry, I don't know it because I have gone out. So Okay, no problem. धन्यवादः. धन्यवादः. K.A. Barnishwari. Barnishwari. Yes, namaste ji. नमस्ते. वक्तुं शक्यते वा? Sir, I can read, sir. 61 लेन्दु 61 तः पठितुं शक्यते वा? Han. पठतु. छन्दसि पुनर्वस्वोरेकवचनं छन्दसि पुनर्वस्वोरेकवचनं विशाखयोक्ष दिश्य पुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्वचनं नित्यं स्वरूप जी द्विवचनं नित्यं बहुवचनस्य द्विवचनं नित्यं बहुवचनस्य द्विवचनं नित्यं स्वरूपानामेकशेष एकविभक्तौ वृद्धौ यूना तल्लक्षणेक्षधेव तल्लक्षणेक्षधेव विशेषः स्त्री पुंवच. Sir, please scroll down, sir. स्त्री पुंवच. स्त्री पुंवच पुमान् स्त्रिया भ्रातृपुत्रौ स्वसृदुहितृभ्यां नपुंसकेनैकवच्चास्यान्यतरस्यां पिता मात्रा स्वशुरस्वस्वा त्यधाधीनि सर्वैर्नित्यं. Sir, please scroll. ग्राम्य पशु संगोष्व तरुणेक्षु स्त्रीं गांगुटाधि उत्पदात् उपृक्त छन्दसि पुनर्वस्वो स्त्रियो दश इति पाणिनीय सूत्रपाठे प्रथमाध्याये द्वितीयः पादः. अस्तु, धन्यवादः. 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 Anybody ready for Tritiya Pada? Now we are going to go for Prathama Adhyaya Tritiya Pada. Mohini. Where is Mohini? Mohini Bhagini. I have to read the Tritiya Padaha because I did not memorize. No problem, you can read. Can you share? पुस्तकम् अस्ति वा भवत्याः समीपे? अस्तु, पठतु. I may be a little bit slow. Bhuvadayo dhatavah apadeshe janunasika itam halantyam. Apadeshe or upadeshe? Upadeshe janunasika itam halantyam navibhaktau tusmaha adirnyitudavaha shaf pratyayasya. Can you scroll up? Chutu shaktva dadhite tasya lopaha yatha sankhyamanudesha samanam svaritenadhikaraha anudattangitam atmane padam
अनुदात्त एकनिमिषम् अनुदात्तङित आत्मनेपदम् अनुदात्तङित आत्मनेपदं भावकर्मणोः कर्तरि कर्मव्यतिहारे न गति हिंसार्थेभ्यः इतरेतरान्यो न गति हिंसार्थेभ्यः तेभ्यः न गति हिंसार्थेभ्यः इतरेतरान्योन्योपपदाच्च निर्विशः परिव्यवेभ्यः क्रियः विपराभ्याङ्जेः Scroll up, please. आनोदो आङ्गोदो नास्य विहरणे क्रीडोऽनुसम्परिभ्यश्च समवप्रविभ्यस्थः प्रकाशन्नस्थेयाख्ययोश्च उदोनूर्ध्वकर्मणि अपान्मन्त्रकरणे अकर्मकाच्च उद्दीप्यान्तपः आङ्गोह्यमहनः रमो समोगं ऋच्छिपृच्छिस्वरत्यर्तिश्रु विदिभ्यः निसमुपविभ्यो हवः स्पर्धायामङ्गः धन्यवादः अस्तु. So I think we have practiced Tritiya Pada, Spardhaya. Anybody can tell Tritiya Pada once fully after Spardhayamanaha? Sampurnam Bhagini. महोदय Spardhayamanaha. Again solvo. नम तृतीयपादः एव महोदय. ओके. स्पर्धायामाङ्कः अस्तु वा? Again solvo. स्पर्धायामाङ्कः गन्धनावक्षेपणसेवनसाहसिकय प्रदियत्न प्रकटनोपयोगेषु कृञ्यः अदें प्रसखने वे शब्दकर्मणः अकर्मकाच्च सम्माननोत्सञ्जनाचार्यकरण ज्ञानमृति विकनन व्यययेषु नियः कर्तृस्ते चा शरीरे कर्मणि वृत्तिलसर्ग तायनेषु क्रमः उपपराभ्याम् आङ् उद्गमने वेम्पादविहरणे प्रोभाभ्याम् समर्थाभ्याम् अनुपसर्गात्वा उपसर्ग अपग्नवे नः अपग्नवे यज्ञः अकर्मकाच्च एकनिमिषं भगिनि. अपन्नवेज्ञः अकर्मकाच्च सम्प्रदिभ्यामनाद्याने वासनोपसम्भाषण्यानयत्न विमत्तियुपमन्त्रणेषु वदः व्यक्तावाचां समुच्चारणे अनोरकर्मकात् विभाषा विप्रलापे अवाद्ग्रह समप्रतिज्ञाने. धन्यवादः महोदय. धन्यवादः महोदय.
So इदानीं कं श्रीरञ्जनी मोहन रामन्. श्रीरञ्जनी भगिनी अस्ति वा भवती? अस्तु, is not responding. श्रीरञ्जनी भगिनी. आम् सर. So up till Avad Graha, from there Avad Graha, can you take from there? Number 51. 1351. अवाद्रः Avad Graha. Just a minute. अवाद्ग्रहः समप्रतिज्ञाने उदश्चरसकर्मकात् समस्तृतीया युक्तात् तानश्च चतुर्थ्यर्थे उपाद्यम स्वकरणे न्याश्रुस्मृदृशां सनः नानोर्ज्ञः प्रत्याङ्भ्यां शदेशितः म्रियते प्रत्याङ्भ्यां श्रुवः शदेशितः म्रियते लुङ्लिङ्गोश्च पूर्ववत् सनः आं प्रत्ययस्वत् कृञोनुप्रयोगश्च प्रोपाभ्यां युजेरयज्ञप्रायत्रेषु समक्ष्णुवः. धन्यवादः. वसुधा श्रीकांत. वसुधा श्रीकांत अस्ति वा? आम् महोदय. So समः क्ष्णुवः, from there can you tell? आम् महोदय. समः क्ष्णुवः भुजो अनवने नेरणौ यत्कर्मणौ चेत् सकर्तात् अनाध्याने भीष्म्योर्भये रञ्चो प्रलम्बने लियः सम्मानशालिनी कर्णयोश्च मिथ्यात्रियोऽभ्यासे स्वरितङ्गितः कर्तृभिप्राये क्रियाफले अपाद्वदः निचश्च समुद्यो यमो ग्रन्थे अनुपसर्गाद्वः विभाषोपपदेन प्रतीयमाने शेषात् कर्तरि परस्मै पदम् अनुपराभ्यां क्रियः अभिप्रत्ययतेभ्यः क्षिपः प्राद्वहः धन्यवादः. जीवी अय्यर महोदय. जीवी अय्यर महोदय. Okay, he is not responding. Sitaraman, yes. नमस्ते महोदय. Sitaraman. From Parer Mrisha.
परेर्मृषः व्याङ्परिभ्योऽरमः उपाच्च विभाषा कर्मकात् बुधयुधन शचनेङ् प्रद्रुसृभ्योऽणेः पुद्रुसृभ्योऽणेः निकरणचलनार्थेभ्यश्च अनावकर्मकचित्तवत्कर्तृकात् चित्तवत्कर्तृकात् Very good. न पादम्याङ्यमाङ्यस परिमुख रुचि धृति वदवसः. Excellent. वा क्यशः द्युद्भ्यो लुङि वृद्भ्यस्यसनोः लुटि च क्लृपः भुवादय क्रीडोऽनुवेपादं म्रियते प्राद्वहस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः. Excellent. Samay Uttam Mahodaya. Dhanyavadah. So we'll practice again. We have to do fourth pada. We have to practice more. We'll be entering the Ditiya Adhyaya, Ditiya pada from next class after few practice sessions. Maybe next class is on Tuesday. Please don't miss classes, because if we don't have time to practice, this class will become a practice for all of us. So at least we can hear to some people telling, and that becomes a practice for us. Many times when we hear, we get it more than when we sit and read. So when I hear something, I catch it, my brain catches it faster. So we will all attend the class regularly and make sure we all listen and catch it faster. See, I will tell you one example. I'll give you one example. Sushila Bhagini, Sushila Subramanian is there in this class. She has done the all 8 adhyayas last time. And she has given the exam as a Parayana Karta. She has given all 8 adhyayas, 32 padas she has finished. She is attending this class without missing even a single class. She is the inspiration for me. She wants to listen to Ashtadhyayi and make sure all the words are heard again and again. That is her determination. She knows almost, if I ask her anything, she is going to tell the entire thing. She knows. She is around 75-80 years. I will tell you one incident about Sushila Bhagini, which is an inspiration for all of us, with her permission. When she was not well during COVID time and afterwards also, when she was not well, she was in the ICU. I had announced a test for Ashtadhyayi. She was, after the doctor has done the operation for her, she got up from her anesthesia. She was just recovered. From the ICU, she is logging in and she is giving the test. That is the determination of Sushila Bhagini. So she is my inspiration for this Ashtadhyayi class. And I became a better teacher only after seeing her. Such determination she is having. We should all get inspired by such people. From the ICU, she is taking a test. She could have requested me, she could have written a message to me, written a mail to me, or asked her husband to write a mail to me, asking me, saying that she is admitted to hospital, I will take the test later. But she did not do like that. She told the doctor that she has a test. Can he postpone the operation? The doctor said, it's very important operation, you have to undergo this. After he successfully completed the operation, she is taking a test from the ICU. I am not joking. This is not a joke, and she has done this last batch. And she is attending this class just to get or catch up all the words back. Because this Ashtadhyayi, if we keep on doing Avarti only, it will be there, it will remain. Otherwise, we will forget. So let us all attend the class regularly and take benefit from this. Dhanyavadaha. Ram Ram Ram. Loka samasta sukhino bhavantu. Ram Ram.